नमः। ॐ सुराध्यक्षाय नमः। ॐ धर्माध्यक्षाय नमः। ॐ कृताकृताय नमः। ॐ चतुरात्मने नमः। ॐ चतुर्व्यूहाय नमः। ॐ चतुर्दंष्ट्राय नमः। ॐ चतुर्भुजाय नमः। ॐ भाजिष्णवे नमः। ॐ भोजनाय नमः। ॐ भोक्त्रे नमः। ॐ सहिष्णवे नमः। ॐ जगदादिजाय नमः। ॐ अनघाय नमः। ॐ विजयाय नमः। ॐ जेत्रे नमः। ॐ विश्वयोनये नमः। ॐ पुनर्वसवे नमः। ॐ उपेन्द्राय नमः। ॐ वामनाय नमः। ॐ प्रांशवे नमः। ॐ नमोघाय नमः। ॐ शुचये नमः। ॐ ऊर्जिताय नमः। ॐ अतीन्द्रियाय नमः। ॐ सङ्ग्रहाय नमः। ॐ सर्गाय नमः। ॐ धृतात्मने नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ वेद्याय नमः। ॐ वैद्याय नमः। ॐ सदायोगिने नमः। ॐ वीरघ्ने नमः। ॐ माधवाय नमः। ॐ मधवे नमः। ॐ अतीन्द्रियाय नमः। ॐ महामायाय नमः। ॐ महोत्साहाय नमः। ॐ।